विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः। भूतकृद्भूतभृद्भावो भूतात्मा भूतभावना। भूतात्मा परमात्मा च मुक्तानां परमागतिः। अव्ययपुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च। योगो योगविदां नेता प्रधानपुरुषेश्वरा। नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः। सर्वः सर्वसुखस्थानिर्भूताधिर्निरव्ययः। सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः। स्वयम्भू शम्भुरादित्य पुष्कराक्षमास्वनः। अनादिनिधनो दाता विधाता दातुरुत्तमः। अप्रमेयो ऋषिकेश पद्मनाभोमरप्रभुः। विश्वकर्मा मनुस्वष्टविष्टविरो ध्रुवः। अग्राह्य शाश्वत कृष्ण लोहिताक्षप्रदर्दनः।